एकदा विद्यानगरतः द्वौ तरुणौ एकः वृद्धः एकः तरुणः आगतवन्तः यात्रासमये तरुणः वृद्धस्य उत्तमसेवा कृता। तदर्थं सः प्रसन्नः भूत्वा वदति, साक्षिगोपालस्य पुरतः वचनं ददाति, अहं भवतः कृते मम पुत्रीं दास्यामि। सः अस्तु इति उक्त्वा निर्गच्छन्ति तेषां गृहं। वृद्धः यथा अभवत्, सः अहं यथा वचनं दत्तवान् इति वदति। तदा सः वदति, तस्य पुत्रः एतत् श्रुत्वा यथा न भवति, सः निर्धनः वयं तस्य सः धनमेव नास्ति, कथं दातुं शक्नुमः इति। अनन्तरं सः वदति, अहं किमपि न कर्तुं शक्नोमि, अहं तु वचनं दत्तवान् अस्मि। अनन्तरं सः वदति, भवान् वदतु, अहं किमपि न स्मरामि इति। अनन्तरं यद् भवितव्यं तदहं पश्यामि। सः अस्तु इति वदति। अनन्तरं सः तरुणः आगत्य पृच्छति, भवान् यथा ददामि पुत्रीमिति उक्तवान्, न दत्तवान् खलु? सः वदति, अहं किमपि न स्मरामि। तद् दृष्ट्वा सः वदति, असत्यकथनतः नरकप्राप्तिः भविष्यति। तदा तस्य पुत्रः आगत्य वदति, भवान् मम पितायै मिश्रिताहारं दत्त्वा यथा कृतवान् अस्ति, तदर्थं भवान् अस्माकं कृते सः मम पिता एव यथा दत्तवान् इति साक्षी आवश्यकः। गोपालः एव साक्षी इति वदति। अस्तु इति पुनः सः वदति, भवान् अत्रैव स्वीकृत्य आगच्छतु, तदा एव वयं सः अस्तु इति तत्र गच्छति। अनन्तरं गोपालः कृते यथा अभवत्, भवान् आगन्तव्यं, यथा सर्वम् अभवत्, भवान् आगन्तव्यमेव इति वदति। सः वदति, अहं तु विग्रहरूपे अस्मि, अहं न आगच्छामि। सः वदति, भवान् सः यः वक्तुं शक्नोति, सः चरितुं च शक्नोति इति। अनन्तरं सः अस्तु, अहम् आगच्छामि, किन्तु मम कृते द्वौ एतत् सन्ति नियमः। भवान् प्रतिदिनं मम कृते नैवेद्यं सर्वं दातव्यम्। अनन्तरं नैवेद्यं पुनः पृष्ठतः न द्रष्टव्यं, कुत्र पश्यति तथैव। अनन्तरं सः वदति, अहं कथं ज्ञास्यामि, तस्य भवान् आगच्छन् अस्ति इति। तदा सः वदति, मम पादौ अस्ति, तस्य पुरतः भवतः कृते ज्ञातुं शक्नोति इति। सः अस्तु इति उक्त्वा भवति। अनन्तरं किञ्चित् विद्यानगरस्य कृते किञ्चित् दूरे आसीत्, तदा एव नूपुरस्य ध्वनिः न आगच्छति। अनन्तरं एषः तरुणः न आगच्छन् अस्ति खलु, द्रष्टव्यमेव इति पश्यति यथा। अनन्तरं सः कृष्णः तत्रैव भूत्वा वदति, भवान् सर्वेषाम् अत्रैव भवतु, अहम् अत्रैव स्थातुम् इच्छामि। सः अस्तु इति उक्त्वा सर्वान् ग्रामस्थान् सर्वान् एतत् कर्तुं न्यायार्थं तत्र स्वीकृत्य गच्छति। अनन्तरं सः अस्तु इति तस्य पुत्रीं वृद्धः दास्यति। कृष्णः एव वदति, अनन्तरं एषः एव मम पुरतः यथा वचनं दत्तवान्। अनन्तरम् अग्रे एकः राजः आगत्य तत् सर्वम् एकं मन्दिरं कारयित्वा तत्र स्थापयति।